अथ श्रीराम अष्टोत्तरशतनामस्तोत्रम् हरिः श्रीराघवं दशरथात्मजमप्रमेयं सीतापतिं रघुकुलान्वयरत्नदीपम् आजानुबाहुमरविन्ददलायताक्षं रामं निशाचरविनाशकरं नमामि वैदेहीसहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने संस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं वरतादिभिः परिवृतं रामं भजे श्यामलम् श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः श्रीमान् राजेन्द्रो रघुपुङ्गवः रघुपुङ्गमः जानकीवल्लभूजैत्रो जितामित्रो जनार्दनः विश्वामित्रप्रियोदान्तः शत्रुजिशत्रुतापनः वालिप्रमथनो वाग्मी सत्यविक्रमः सत्यव्रतो रतधरः सदा हनुमदाश्रितः कौसलेयः करध्वंसी विराधवधपण्डितः विभीषणपरित्रातां हरकोतण्डखण्डनः सप्तदालप्रभेता च दशग्रीवशिरोहरः जामदज्ञमहादर्पां धलनस्ताटकान्तकः वेदान्तसारो वेदात्मा भवरोगस्य भेषजम् दूषणत्रिशिरोहन्ता हन्तां त्रिमूर्तिस्त्रिगुणात्मकः त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्र्यकीर्त्यनः त्रिलोकरक्षको धन्वी दण्डकारण्यपावनः अहल्याशापशमनः पितृभक्तो वरप्रदः जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः वृक्षवानरसङ्घाती चित्रकूटसमाश्रयः जयन्तप्राणवरदः सुमित्रापुत्रसेवितः सर्वदेवादिदेवश्च मृतवानरजीवनः मायामारीच हन्ता च महादेवो महाभुजः सर्वदेवस्तुतः सौम्यो ब्रह्मण्यो मुनिसंस्तुतः महायोगीमहोदारः सुग्रीवेप्सितराज्यदः सर्वपुण्याधिकबलः स्मृतसर्वाघनाशनः आदिदेवो महादेवो महापुरुष एव च पुण्योदये दयासारः पुराणपुरुषोत्तमः स्मितवक्त्रोपिताभाषी पूर्वभाषी च राघवः अनन्तगुणगम्भीरो धीरोदात्तगुणोत्तमः मायामानुषजानित्रो महादेवादिपूजितः सेतुकृज्जितवारीशः सर्वतीर्थमयो हरिः श्यामाङ्गः सुन्दरः शूरः पीतवासाधनुर्धरः सर्वयज्ञाधिपो यज्वां जरामरणवर्जितः शिवलिङ्गप्रतिष्ठातां सर्वावगुणवर्जितः परमात्मा परं ब्रह्मा सच्चिदानन्दविग्रहः परं परं धामां पराकाशः परात्परः परेशः पारगः पारः सर्वदेवात्मकः परः श्रीरामाष्टोत्तरशतं भवतापनिवारकं सम्पत्करं त्रिसन्ध्यासु पठतां भक्तिपूर्वकम् रामाय रामभद्राया, रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः हरिः ओम्